नमो भगवते रुद्राय ओम् नमस्ते रुद्रमण्यव उतोत इशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या त इषुः शिवतमा शिवम् बभूव ते धनुः शिवा शरव्या या नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरापापकाशिनी तया नस्तनु वाशन्तमया गिरिशन्ताभि चाकशीः यामिषुम् गिरिशन्तास्ते बि शिवाङ्गिरित्रताम् कुरु माहि पुरुषम् जगत् शिवे नव च सात्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुम्सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहेकश्च सर्वा आञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सु ये रुद्रा अभितो सहस्रशो श्रिता सहस्रशो वैश्यागुम् हेडयेमहे असव्योपसर्पतिनीलग्रेवो विलोहितः उदैनम् गोपा अदृशन्न दृशन्नुदहार्यः तैनं विश्वा भूतानि स दृष्टो मृडयाति नः नमो अस्तु नीलग्रेवाय सहस्राक्षाय मेढुषे हर शिव शङ्कर शिरडि पुरीश्वर శివంకర శిరడి పురీర సాయినా ఎవరైతే ఆర్తితో నమశివా అని అంటారో వారు విశేష ద్రవ్యాలతో అభిషేకించుకున్నా సంతోషిస్తాడో లేదో తెలియదు కాని పరమశివుడు ఆర్తితో ఏ భక్తుడైతే నమశివాయ అని హృదయపూర్వకంగా పిలుస్తాడో అప్పుడు ఆయన సంతోషిస్తాడట విశ్వా భువనా సర్వాన అగ్నిర్నాదేవీ దాతూ నక్షత్రమి జన్మ నక్షత్ర వశాత్తు నామ నక్షత్ర వశాత్తులున్నా ఈ నక్షత్ర హారతిని దర్శించడం వల్ల ఆయా దోష పరిహారములు జరుగును